ॐ मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 25तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 25तमे पाठे तत्र वयं तदेव पदस्य पदात् अपदान्तस्य मूर्धन्यः इति अधिकारत्रयान्तर्गतत्वेन तत्र चतुस्सूत्रीया पठिता क्रमशः युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वाङ्नावौ इति बहुवचनस्य वस्नसौ इति ते मया वेकवचनस्य इति त्वामौ द्वितीयायाः इति च सूत्रं वयं गते पाठे पठितवन्तः। सम्यक्। अत्र सूत्राणि तु विगतपाठे एव आरब्धानि, परन्तु गते पाठे एतत् सूत्रचतुष्टयसम्बद्धम् उदाहरणं किं किं भवति, कानि अत्र उदाहरणानि भवन्ति, तानि उदाहरणानि अत्र अस्माभिः पठितानि। तत्र शीशस्त्वाववतु मापीह दत्तास्ते मेऽपि शर्मसः स्वामी ते मेऽपि स हरिः पातु वामपि नौ विभुः इति प्रथमः श्लोकः पठितः। सुखं वा नौ ददात्वीशः पतिर्वामपि नौ हरिः सोऽव्याद्वो नः शिवन्वो नो दद्यात् सेव्योऽत्र वः सनः इति द्वितीयश्च श्लोकः, द्वितीयञ्च पद्यं तत्र अस्माभिः पठितम्। तत्र अनुदात्तं सर्वमपादादौ इत्यत्र अपादादौ इति कुतः उक्तम् तद्विषये अस्माभिः चर्चा क्रियमाणा वर्तते। अत्र उक्तान् सर्वान् विचारान् दृष्ट्वा ततः परं वयं युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वाङ्नावौ इत्यस्मिन् सूत्रे स्थग्रहणं कुतः कृतं वर्तते इत्येतस्मिन् विषये अपि अचिरेण एव द्रक्ष्यामः। तत्र विमर्शः प्रचलति यत् अपादादौ इति यदि नोच्येत तर्हि पादस्य आरम्भे विद्यमानयोः अपि तत्र षष्ठ्याद्यन्तयोः युष्मदस्मदोः यथा यथम् एते उक्ताः आदेशाः प्राप्नुयुः ये तु नापेक्षिताः। तत्र वेदैरशेषैः संवेद्योऽस्मान् कृष्णः सर्वदावतु इति कस्यचित् श्लोकस्य तत्र पादद्वयं पुरस्कृत्य अत्र प्रत्युदाहृतवान् ग्रन्थकारः। एवं खलु। तत्र केचन विचाराः, केचन पक्षाः अस्माभिः श्रुताः। तन्नाम द्वितीयपादस्य आरम्भे भवति अस्मान् इति, नाम पादादौ भवति, अतः कृत्वा अस्य स्थाने तत्र नाम नः
इति आदेशः न भवति, नस् इति आदेशो न भवति। यतोहि तत्र बहुवचनस्य वस्नसौ द्वितीया बहुवचनान्तयोः वस्नसौ स्तः इति तस्य अर्थः दृष्टः। षष्ठ्यादिषु द्वितीया अपि अन्तर्भवति। एवं तर्हि प्रकृते नः इति आदेशो न भवति, यतोहि पादादौ इदं भवति। पुनः तत्र आक्षिप्तं यद्भोः अत्र तु पादादौ अस्मान् शब्दः नास्ति, तस्य विकृतः रूपः स्मान् इति अस्ति। अकारः तु तत्र एकादेशं प्राप्तवान् अस्ति। अतः तत्र एकादेशं यदि कुर्मः, एकादेशः यः ओ इति जातः वर्तते, संवेद्योऽस्मान् ओ इति, तस्य पूर्वान्तवद्भावं यदि कुर्मः तर्हि अस्मान् इति शब्दः अत्र नास्ति। परादिवद्भावं यदि कुर्मः तर्हि पादभङ्गापत्तिः जायते। तर्हि अयं पादः पादत्वेन न तिष्ठति। पादत्वेन यदि न तिष्ठति तर्हि पादस्य आरम्भे अस्मान् इति शब्दस्य परिगणनम् अपि अत्र न भवति इति। तर्हि तत्र उक्तं यत् अस्मान् इत्येतस्य अस्मच्छब्दसम्पादनाय एकदेशविकृतन्यायः आश्रयणीयः। एकदेशः विकृतश्चेदपि अयम् अस्मच्छब्दः अस्मच्छब्द एव। सम्यक्। अथवा परादिवद्भावेन अस्मच्छब्दता अत्र वक्तव्या। तस्मात् तत्र पादादित्वं लभ्यते। किञ्च तत्र पपादभङ्गता यथा न स्यात् तदर्थम् एकादेशस्य पूर्वान्तवद्भावः वक्तव्यः। उभयोः प्रवृत्त्या अत्र इष्टानि प्रयोजनानि साधनीयानि। तत्र व्याख्यात्रापि उक्तम् उभयथा आश्रयणेन अन्तादिवत् इति यत्पूर्वम् अस्माभिः श्रुतम् अन्तादिवच्च इति सूत्रपठनवेलायां व्याख्यायां तद्वस्तुतः नास्ति इति अग्रे अस्माभिः निरूपयिष्यते इति उक्तम्। इति उक्त्वा ततः परं तेन कथितं यत्कथितं तद् गतपाठस्य अन्ते अस्माभिः दृष्टम्। अतः ताः पङ्क्तीः एकवारम् अत्र पठामः। तत्र केचित्तु अपादादौ किं युष्मान् रक्षतु गोविन्दः अस्मान् कृष्णः सर्वदावतु इति प्रत्युदाहरन्ति इति। एवं खलु युष्मान् इति पश्यन्तु पादादौ वर्तते इति, परन्तु इदं प्रत्युदाहरणं न युज्यते इति खण्डितं व्याख्यात्रा। किं कुतः तन्न युष्मान् इत्यस्य पदात् परत्वाभावादेव अप्राप्तेः इति। एवं खलु नाम युष्मान् इति यद् वर्तते तत् पदात् परतः नास्ति। इतः एव अत्र श्लोकस्य अथवा वाक्यस्य वा आरम्भः भवति। श्लोके वाक्यं न भवति इति नास्ति। वाक्यं तु श्लोके अपि भवति, वाक्यत्वं तु श्लोके अपि भवति। एकतिङ् वाक्यम् इति अग्रे अस्माभिः पठिष्यते। सम्यक्। आम्, तर्हि तत्र उच्यते अस्मान् इत्यस्य इतः अग्रे पठनीयं वर्तते अस्माभिः। अत्र किञ्चित् विमर्शः अवशिष्टः इति उक्तमासीत्। किञ्चित् विमर्शं कृत्वा एव अग्रे गमिष्यामः। एवञ्च एतावान् विषयः अस्माभिः तत्र गते पाठे पठितः। अयञ्च अस्माकं क्रमे तत्र हलन्तपुल्लिङ्गप्रकरणस्य 52तमः पाठः प्रवृत्तः। अधुना तावत् प्रकरणस्यास्य 53तमः पाठः आरब्धो भवति। समीचीनं। तत्र 53 अस्मिन् पाठे अग्रे सरामः। तत्र पङ्क्तिः वर्तते
अस्मान् इत्यत्र तु पदात् परत्वे अपि समानवाक्यस्थपदात् परत्वाभावात्। एवं खलु? किं कथयति? आम्, अस्मान् इत्यस्य तु पदात् परत्वे अपि, नाम पदात् परत्वं वर्तते। क्व? युष्मान् रक्षतु गोविन्दः, अस्मान् कृष्णः सर्वदावतु इति। नाम पदात् परत्वम् अस्ति चेदपि वाक्यस्थपदात् परत्वाभावात्, नाम एकमेव वाक्यमपेक्षितम् अस्ति अत्र। वाक्यान्तरस्य यदि किञ्चन पदं वर्तते, तस्मात् पदात् परतः विद्यमानस्य अस्मान् इत्यादिकस्य नः इत्यादयः आदेशाः भवितुं नार्हन्ति। एतद् किञ्चित् अत्र जागरूकतया अवधारणीयम्। यैः इदं प्रत्युदाहरणाय अयं श्लोकांशः स्वीकृतः खलु। युष्मान् रक्षतु गोविन्दः, अस्मान् कृष्णः सर्वदावतु इति। नाम प्रकृते श्लोकः एकः अङ्गीकुर्मः, परन्तु अत्र वाक्यद्वयं वर्तते। पादद्वयम् अस्ति तदपि सत्यं, परन्तु वाक्यद्वयं वर्तते। युष्मान् रक्षतु गोविन्दः इति एकं वाक्यम्, अस्मान् कृष्णः सर्वदावतु इति च अपरं वाक्यं भवति। एकतिङ् वाक्यम् इति अग्रे वक्ष्यते। सम्यक्। तर्हि युष्मान् रक्षतु गोविन्दः, अत्र रक्षतु इति एकं तिङन्तं वर्तते, अतः युष्मान् रक्षतु गोविन्दः इति एकं वाक्यं सम्पन्नं भवति। अस्मान् कृष्णः सर्वदावतु इति एकं वाक्यान्तरं भवति। नाम भिन्नं भिन्नं वाक्यद्वयम् अत्र वर्तते। तत्र नाम एकस्मिन्नेव वाक्ये तत्र यत् पदं वर्तते, तस्मात् पदात् परतः विद्यमानस्य अस्मान् इत्यादिकस्य तत्र आदेशः कर्तुं शक्यः। वाक्यान्तरस्य पदम् आश्रित्य अस्मान् इत्यादिकस्य नस् इत्यादि आदेशः कर्तुम् इत्यादिः आदेशः कर्तुं न शक्यः। अत्र तादृशी स्थितिः अस्ति। दीक्षितवर्येण तु मूले यदुदाहरणं प्रस्तुतं तस्मिन् उदाहरणे तु समानवाक्यता वर्तते। तत्र पश्यामः, वेदैः अशेषैः संवेद्यः अस्मान् कृष्णः सर्वदावतु। इदं समग्रमपि एकमेव वाक्यं वर्तते। वेदैः अशेषैः संवेद्यः अस्मान् कृष्णः सर्वदा अवतु, नाम सः कृष्णः यः अशेषैः वेद्यैः संवेद्यः नाम ज्ञेयः, सः अस्मान् सर्वदा अवतु नाम अस्माकं सर्वदा रक्षां करोतु इति, अवरक्षणे इति। इदमेकमेव वाक्यं वर्तते। अतः संवेद्यः इति पदमाश्रित्य पदात्, नाम संवेद्यः इति पदात् परतः अस्मान् इत्यस्य नस् इति आदेशः प्राप्तः, परन्तु सः सर्वमपादादौ अनुदात्तं, सर्वमपादादौ नाम अपादादौ इति वचनग्रहणसामर्थ्यात् अत्र सः नस् इति आदेशः न प्रवर्तते इति भावः। एवं खलु। अतः तत्र दीक्षितेन यत् प्रत्युदाहृतं तदेव युज्यते। इदं तु प्रत्युदाहरणं न सम्भवति। युष्मान् रक्षतु गोविन्दः, अस्मान् रक्षतु सर्वदा, अस्मान् कृष्णः सर्वदावतु। अत्र युष्मान्
अस्मान् इति उभयमपि अत्र उदाहरणत्वेन प्रत्युदाहरणत्वेन न सम्भवति एवं खलु। ततः अपि च प्रत्युदाहरणं किं दलमाश्रित्य इति चेत् अपादादौ इति दलमाश्रित्य, दलं नाम पदम् अथवा भागविशेषमाश्रित्य इति भावः। सम्यक्। आम्, दीक्षितेन उक्तं यदुदाहरणं तस्य समर्थनोपायास्तु उक्ताः एव। तत्र एकदेशविकृतन्यायः वा आश्रयणीयः अथवा पूर्वान्तपदभावः परादिपदभावः इति युगपद आश्रयणीयः इति तत्रोक्तम्। अपि च उभयतः आश्रयणेनान्तादिवत् इत्येतस्मिन् विषये तु वयम् अग्रे पठिष्यामः इति चाप्युक्तमेव। समीचीनम् इत्यस्ति विषयः। अधुना वयम् अग्रे गच्छामः। तत्र कथयति ननु युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयान्तयोः इत्येव सूत्र्यताम्। तत्र चतुस्सूत्र्यां प्रथमं सूत्रं पठितं खलु। किं युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वाङ्नावौ इति। तस्य सूत्रस्य अर्थोऽपि दृष्टः खलु। पदात् परयोः अपादादौ स्थितयोः अनयोः षष्ठ्यादिविशिष्टयोः नौ इत्यादेशौ स्तः। तत्र स्थग्रहणं कृतं खलु। तद् मास्तु इति तद् पूर्वपक्षी कथयति। नाम अग्रे पङ्क्तिं पुनः पठामः। ननु युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयान्तयोः इत्येव सूत्र्यताम्। नाम एवं रीत्या एव अत्र सूत्रकरणं भवतु इति। किं स्थग्रहणेन, नाम तत्र स्थग्रहणं कुतः? षष्ठी चतुर्थी द्वितीयास्थयोः इति उक्तं खलु। साक्षात् उच्यतां द्वितीयास्थयोः इति किमर्थं? स्थग्रहणं कुतः? तर्हि तत्र कथयति स्थग्रहणे अपि कथञ्चित् तस्यैव अर्थस्य लाभात्। नाम स्थग्रहणं करोति यदि तदापि तादृशं सः अर्थः एव अत्र लभ्यते खलु। कः अर्थः? षष्ठ्यन्तः अर्थः, चतुर्थ्यन्तः अर्थः, द्वितीयान्तः अर्थः। नाम युष्मदस्मदी एते द्वे शब्दरूपे तत्र मूलप्रातिपदिकत्वेन न, परन्तु षष्ठी विभक्त्यन्तत्वेन, चतुर्थी विभक्त्यन्तत्वेन, द्वितीया विभक्त्यन्तत्वेन पदरूपतया स्वीकरणीये। पदत्वेन एतत् शब्दौ स्वीकर्तव्यौ इति वा तत्र अर्थः खलु अपेक्षितः। तर्हि स्थग्रहणे कः विशेषः? स्थग्रहणं विहायापि अस्माभिः प्रकृते युष्मदस्मदोः इति सूत्रम् इत्यादिसूत्रं युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयान्तयोः इति खलु वक्तुं शक्यते। कथयति अग्रे इत्यतः आह स्थग्रहणादिति मूले पश्यामः। तत्र उक्तं स्थग्रहणात् श्रूयमाणविभक्तिकयोरेव। स्थग्रहणात् श्रूयमाणविभक्तिकयोः एव। नाम स्थग्रहणमत्र कृतं वर्तते इति कृत्वा यत्र साक्षात् युष्मदस्मदशब्दाभ्यां सूत्रे परिगणिताः याः विभक्तयः षष्ठी चतुर्थी द्वितीया इत्यादयः, तासां सर्वासाम् अपि तत्र श्रवणं स्यात्। नाम तत्तदुदाहरणे तत्तद्विभक्तौ
षष्ठ्याः प्रसङ्गश्चेत् षष्ठ्याः श्रवणं तत्र स्यात्, साक्षात् श्रूयमाणा सा स्यात्। चतुर्थी यदि अस्ति तर्हि चतुर्थ्याः तत्र श्रवणं जायमानं स्यात्। द्वितीया वा यदि तत्र अस्ति तर्हि द्वितीयायाः साक्षात् श्रवणं तत्र जायमानं स्यात्। एवं खलु। अतः तत्र एवं रीत्या अस्माभिः प्रवर्तनीयं। नाम यत्र विभक्तेः श्रवणमेव न जायमानं वर्तते तत्र एते आदेशाः न भवेयुः। एवं किल व्याख्याता कथयति स्थग्रहणादिति कथयति स्थाधातुः अहानं वर्तते। न हानिः अहानिः। अहानिर्नाम अत्यागः। ओहाक्त्यागे इति धातोः क्तिन् प्रत्ययः यदि क्रियते तदा हानि इति शब्दः सिद्धः भवति। एवं खलु। हा इति त्यागार्थः तस्मात् क्तिनः यः तिक्ति इति वर्तते तस्य स्थाने तत्र नकारः इति आदेशः कर्तव्यः भवति। अतः तत्र अहान्यर्थे अयं भवति। अत्र प्रयुक्तः धातुः स्थग्रहण यतोहि स्थ इत्यत्र उपपदसमासत्वात् उपपदसमासार्थं स्थ इति धातुः ग्राह्यः भवति खलु। तस्य अर्थविषये यदि उच्यते वस्तुतः स्थाधातोः अर्थः कः? नाम सामान्येन धातुपाठेषु अर्थः कः दृश्यते इति चेत् तत्र ष्ठागतिनिवृत्तौ इति अर्थः दृश्यते। परन्तु तत्र अहानिः नाम न हानिः अहानिः अत्यागः इति अर्थः अत्र स्वीकृतः वर्तते। कथयति समये तिष्ठ सुग्रीव इति यथा समये तिष्ठ नाम मर्यादायां तिष्ठ, मर्यादायाः त्यागं न कुरु। तिष्ठ इत्यत्र स्थाधातुः वर्तते। तत्र स्थाधातुः अत्यागे उक्तः वर्तते। नाम समये तिष्ठ नाम मर्यादायां तिष्ठ, मर्यादायाः त्यागं मा कुरु सुग्रीव इत्यादौ यथा तद्वत्। तदेव अग्रे कथयन्नस्ति समये मर्यादायां विषये। समये अर्थात् मर्यादायां विषये अनुवृत्तिं मा हासीः इति गम्यते। नाम तत्र रामायणप्रसङ्गानुसारम् अनुवृत्तिं मा हासीः नाम हसनं मा कुरु। यथा यथा मया किमपि उच्यमानं वर्तते, मया यद्यद् वर्तनं क्रियमाणं वर्तते, मम अनुवृत्तिं सर्वत्रापि तत्र किमपि श्रुत्वा वा किमपि अनुभूय वा तत्र वृथा हसनं मा कुरु इति। मा हासि इति तत्र सर्वलकारापवादः लुङ् भवति। तं वयं तिङन्तेषु विस्तरेण द्रक्ष्यामः। आङ्गः योगे तत्र अडागमः न भवति। तस्मिन् विषये किञ्चित् अस्माभिः पूर्वं श्रुतं वर्तते। मा भवान् प्रेदिधत् इति एते धत्यूट्सु इत्यत्र प्रत्युदाहरणप्रपञ्चनवेलायाम्। अस्तु, विस्तरेण तु अग्रे ज्ञास्यते। भवतु अत्र तु स्थाधातोः अहान्यर्थः वर्तते। स च अर्थः कथं भवति, तादृशोऽपि अर्थः स्वीक्रियते वा इति काव्यप्रयोगप्रामाण्येन तत्र प्रमाणितं कुर्वन् अस्ति व्याख्याता। अग्रे गच्छामः। कथयति ततश्च द्वितीया तृतीया क्षन्तव्यः। ततश्च षष्ठी चतुर्थी द्वितीयायाः तिष्ठतः
न परित्यजतः इति व्युत्पत्तिः विवक्षिता। एवं खलु। तत्र क्व द्वितीया तृतीया क्षन्तव्यः षष्ठी चतुर्थी द्वितीया स्थयोः इति द्विवचनम् अस्ति खलु तत्र। अतः तिष्ठति तिष्ठतः तिष्ठन्ति नाम द्वितीया तृतीया षष्ठी चतुर्थी द्वितीयायाः तिष्ठतः नाम षष्ठी चतुर्थी द्वितीया च या वर्तते तस्याः क्षन्तव्यः एतद् प्रथम द्वितीया बहुवचनम् अस्ति किं षष्ठी चतुर्थी द्वितीयाः तिष्ठतः न परित्यजतः नाम षष्ठी चतुर्थी द्वितीयाः अथवा द्वितीया या वर्तते नाम इमः तिस्रः विभक्तयः याः वर्तन्ते ताः तिस्रः विभक्तीः न परित्यजतः इति अर्थः अत्र अवगतः भवति। एवं स्थाधातोः विशिष्टम् अर्थम् आदाय नाम तस्याः परित्यागं न कुरुतः यदा कौ युष्मदस्मत् शब्दौ तदा तादृशयोः एव स्थाने तत्र उक्ताः आदेशाः भवन्ति। कथयति इति व्युत्पत्तिर्विवक्षिता नाम तत्र वस्तुतः एषा व्युत्पत्तिः विवक्षिता वर्तते इति। अग्रे कथयति षष्ठ्यादिविभक्तिपरित्यज्यतोः षष्ठ्यादिविभक्तिः अपरित्यजतोः इत्यर्थः। नाम षष्ठ्यादिविभक्तयः याः वर्तन्ते तासां विभक्तीनां परित्यागं न कुर्वतोः इति नाम तासां परित्यागं न कुर्वन्ति इति। यदा तदा एव कथयति अलुप्तषष्ठ्यादिविभक्तिविशिष्टयोः इति फलति इति भावः। पूर्णतया स्पष्टतां यथा अध्येता प्राप्नुयात् तथा पर्यायान्तरेणापि नाम पर्यायशब्दैरपि व्याख्याय अत्र स्पष्टीकुर्वन्नस्ति व्याख्याता। नाम अलुप्तषष्ठीविभक्तिविशिष्टयोः नाम अलुप्तषष्ठ्यादिविभक्तिविशिष्टयोः नाम यत्र युष्मदस्मदशब्दाभ्याम् इमाः षष्ठी चतुर्थी द्वितीयायाः अलुप्ताः भवन्ति नाम लुप्ताः न भवन्ति समासादिषु तत्र एषा व्यवस्था न तत्र इमे आदेशाः न भवेयुः। तदर्थं नाम इदं ज्ञापनायैव तत्र स्थग्रहणं सूत्रकारेण कृतं वर्तते इति भावः। सम्यक् तर्हि तत्र कथयति इति नाम उदाहरति इदानीं प्रत्युदाहरति अथवा स्थग्रहणस्य किं प्रयोजनमस्ति तद्विषये कथयति। किं कथयति इति युष्मत्पुत्र इति मूले पश्यामः इति युष्मत्पुत्रो ब्रवीति इत्यस्मत्पुत्रो ब्रवीति कथयति पदात् परत्वं सम्पादयितुम् इति शब्दः नाम इदं किञ्चन वाक्यं वर्तते इति युष्मत्पुत्रो ब्रवीति इति युष्मत्पुत्रो ब्रवीति नैव अत्र छन्दः नास्ति नाम छन्दसि अयं विषयः नास्ति इति युष्मत्पुत्रो ब्रवीति इत्यस्मत्पुत्रो ब्रवीति यतोहि अपादादौ इत्युक्तमस्ति तत्र तस्मात् उदाहरणाय पाद एव अपेक्षितः इति नास्ति इत्यपि अत्र न शङ्कनीयं। वाक्यमपेक्षितं तत्र छन्दसि यदि क्वापि पादः वर्तते तत्र न एते आदेशाः भविष्यन्ति। अन्यथा वाक्ये अपि उक्ताः अपेक्षाः
यदि वर्तन्ते सम्यक् समाने एव वाक्ये याः अपेक्षाः उक्ताः वर्तन्ते पदस्य पदात् अनुदात्तं सर्वमपादादौ इति इमाः अपेक्षाः यदि सन्ति तर्हि वाक्ये अपि इमे आदेशाः भवितुम् अर्हन्ति। अस्मिन् विषये अपि अग्रे चर्चा भविष्यति। भवतु। इति युष्मत्पुत्रः ब्रवीति इति अस्ति खलु मूले अपरे किञ्च तत्रैव इत्यस्मत्पुत्रो ब्रवीति पश्यामः। कथयति पदात् परत्वं सम्पादयितुं नाम पदात् परत्वं भवतु कस्य युष्मच्छब्दस्य तदर्थम् इति शब्दः नाम तन्निमित्तं तत्र इति शब्दः आरम्भे पठितः वाक्यस्य। कथयति अग्रे युवयोः युष्माकं वा पुत्रः उभयत्र एकत्र किमुक्तं नाम प्रथमे वाक्ये अत्र किमुक्तम् इति युष्मत्पुत्रः ब्रवीति तत्र युष्मत्पुत्रः इति समस्तपदे युष्मच्छब्दः श्रूयते खलु किञ्च इत्यस्मत्पुत्रो ब्रवीति इत्यस्मिन् वाक्ये अपि अस्मच्छब्दः श्रूयते खलु वा न वा। अतः तत्र कथयति युवयोः युष्माकं वा पुत्रः आवयोः अस्माकं वा पुत्रः इति विग्रहः नाम एवं रीत्या अत्र विगृह्यते। सम्यक्। एवं तर्हि प्रकृते अत्र पश्यन्तु युवयोः इति षष्ठीविभक्तेः द्विवचनं वर्तते। विग्रहं यदा पश्यामः आवयोः अस्माकं वा तत्र आवयोः इति षष्ठीविभक्तेः द्विवचनं वर्तते परन्तु बहुवचनान्ततया अपि अत्र विग्रहः शक्यते। अतः युष्माकं वा पुत्रः अस्माकं वा पुत्रः षष्ठीविभक्तिः वर्तते द्विवचनं वर्तते बहुवचनं च वर्तते। अत्र उभयत्रापि नाम युवयोः युष्माकम् इत्यनयोः स्थाने अस्माभिः उभयत्रापि क्रमशः युवयोः युष्माकम् आवयोः अस्माकम् इत्यत्र क्रमशः नौ वां नौ अपि च नः वः इति आदेशाः पूर्वं पठिताः वर्तन्ते। सम्यक्। कथयति अस्माकं वा पुत्रः इति विग्रहः अग्रे पश्यामः। अत्र विभक्तेः लुकालुप्तत्वात् नाम यदा समासं कुर्मः तदा षष्ठी या वर्तते तस्याः लुक् भवति। युष्मद् ओस् पुत्रसु अथवा युष्मद् आं पुत्रसु समासः यदा क्रियते षष्ठीसमासः ततः प्रातिपदिकसंज्ञा ततः सुपो धातु प्रातिपदिकयोः इत्यनेन सुब्लुक् भवति। एवं किल। कथयति विभक्तेः लुकालुप्तत्वात् श्रूयमाणविभक्तिकत्वाभावात् नादेशप्रवृत्तिः नाम विभक्तेः लुकालुप्तत्वं भवति इति कृत्वा तत्र विभक्तेः श्रवणमेव न जायते। विभक्तेः श्रवणाभावात् तत्र आदेशाः न भवन्ति। नौ तत्र नाम एतद् नः वः इति बहुवचने वा अथवा नौ वाम् इति द्विवचने वा एते आदेशाः न भवन्ति। कुतः विभक्तिः न श्रूयमाणा वर्तते अतः। सम्यक्। अग्रे कथयति तव पुत्रः मम पुत्रः इति विग्रहस्तु न। एवं किल। अत्र एकवचनान्ततया विग्रहः न युज्यते। कुतः कथयति प्रत्ययोत्तरपदयोश्च इति तत्र त्वमादेशयोर्वक्ष्यमाणत्वात्। तथा चेत् तव पुत्रः मम पुत्रः इत्येवं यदि विग्रहः कर्तव्यः तदा निष्पन्नं समस्तरूपं कथं भविष्यति त्वत्पुत्रः मत्पुत्रः। तत्र प्रत्ययोत्तरपदयोश्च इत्यनेन सूत्रेण क्रमशः त्वादेशः मादेशश्च अग्रे वक्ष्यते। अतः अत्र युष्मत्पुत्रः अस्मत्पुत्रः इत्यत्र युवयोः पुत्रः अथवा युष्माकं पुत्रः आवयोः पुत्रः अथवा अस्माकं पुत्रः इत्येवमेव तत्र विग्रहं कर्तुम् उचितं भवति।
एवं खलु? आम्, एतावान् विशेषः अत्र वर्तते। अतः कृत्वा एव प्रकृते तत्र तन्नाम अस्य स्थ इति दलस्य निवेशः कृतः वर्तते इति भावः। सम्यक्। अग्रे वयम् अधुना पठामः। अग्रे वार्तिकम् एकं वर्तते। तद् वार्तिकं किं कथयति इत्येतस्मिन् विषये अपि वयं जानीमः। कः विशेषः तत्र अग्रे उच्यमानः वर्तते। सम्यक्। वार्तिकं वर्तते। समानवाक्ये निघातयुष्मदस्मदादेशा वक्तव्याः इति। पूर्वमस्माभिः पठितं खलु, तत्र अपादादौ इत्यत्र प्रत्युदाहरणं प्रस्तुवन्ति केचन। किं? गोविन्दः अस्मान् कृष्णः सर्वदावतु इति प्रत्युदाहरन्ति। तत्र उक्तम् अस्मान् इत्यादि तु परत्वेपि समानवाक्यस्थपदात् परत्वाभावात्, नाम समानवाक्यत्वमपेक्षितम् अस्ति इत्युच्यते। परन्तु समानवाक्यत्वम् एव अपेक्षितं वाक्यद्वयं स्वीकृत्य तत्र प्रथमं यद्वाक्यं वर्तते तस्य पदमाश्रित्य ततः परतः विद्यमानस्य षष्ठ्याद्यन्तस्य युष्मत्शब्दस्य अस्मत्शब्दस्य वा अस्माभिः किम् आदेशाः न वक्तुं शक्याः वा? न शक्याः इति भवता उक्तं, परन्तु तादृशः नियमः कुत्र वर्तते? किं चतुस्सूत्रीया तावता पठिता, तया एषः अपि नियमः उच्यते वा इति चेत् न, तत्रायं नियमः न उक्तः वर्तते। स च नियमः अधुना वार्तिककृता उच्यमानः वर्तते। अतः वार्तिकमस्माभिः पठितं। समानवाक्ये निगहातयुष्मदस्मदादेशाः वक्तव्याः इति। तर्हि तत्र वार्तिकस्य अर्थः ज्ञेयः वर्तते। तदर्थं वार्तिके विद्यमानानि यानि पदानि सन्ति तेषां पदानां परिचयः प्राप्तव्यः। समानवाक्ये समानं चैतद्वाक्यं च समानवाक्यं समानवाक्यत्वेन तदेव अखण्डवाक्यत्वम् अवगन्तव्यं। यथा समानपदे इत्यत्र वयम् अखण्डपदत्वम् अवगच्छामः, नाम एकमेव वाक्यं, वाक्यद्वयं न स्यात् इति। द्वितीयं पदं तत्र भवति निघातयुष्मदस्मदादेशाः इति। इदं च प्रथमा बहुवचनान्तं भवति। ततश्च वक्तव्याः इत्यपि प्रथमा बहुवचनान्तं भवति। निगः तत्र युष्मच्च अस्मच्च युष्मदस्मदी युष्मदस्मदोः आदेशाः युष्मदस्मदादेशाः निघाताश्च इमे युष्मदस्मदादेशाः निघातयुष्मदस्मदादेशाः। एवं रीत्या अत्र विग्रहः कर्तव्यः इति अहं सद्यः चिन्तयामि। यदि मम चिन्तने कश्चन दोषः भविष्यति वयं पश्चात् परिष्करिष्यामः। सद्यः एतावद् भवतु। वक्तव्याः नाम वाच्याः तदपि प्रथमान्तमेव वर्तते। सम्यक्। अस्तु, ततः अत्र किं कथयति व्याख्याता? वार्तिकस्य अर्थः कः कथयति? निमित्तनिमित्तिनोः एकवाक्यस्थत्वे इति अर्थः। समानवाक्यं नाम एकमेव वाक्यं। निमित्तं नैमित्तिकञ्च, निमित्तं निमित्ती च, निमित्ति अथवा नैमित्तिकम् इत्यपि वक्तुं शक्यते। एवं खलु? तत्र एतेषाम् आदेशानां विधानाय कानिचन निमित्तानि पठितानि खलु अस्माभिः। पदात् परतः
भवेत् सः सः तत्तत्पदं षष्ठ्यादिषु विद्यमानम् एवं खलु युष्मच्छब्दसम्बद्धं वा न वा। अतः तन्निमित्तं यद् वर्तते नाम पदात् परतः एव भवेत् तद् समानवाक्ये एव अपेक्षितम् एकस्मिन्नेव वाक्ये अपेक्षितं समानशब्दः एकपर्यायः अथवा अखण्डत्वपर्यायः यथा तत्र रसाभ्यां नोणः समानपदे इत्यत्र पठितं तद्वत् अग्रे कथयति निघातशब्दः अनुदात्तवाची इति। निघातशब्दः यः वर्तते सः अनुदात्तार्थे प्रयुज्यते इत्यपि अत्र बुद्धौ स्थापनीयम्। सम्यक् ततः अग्रे कथयति एकतिङिति तत्तु पश्चात् वक्ष्यते। एतावता यानि उदाहरणानि निर्मितानि तेषाम् उदाहरणानाम् एव नियमनम् एतेन कृतं केन वार्तिकेन नाम एते ये केऽपि आदेशाः अस्माभिः पठिताः तेषां तत्र नाम उदाहरणत्वेन यानि कानि अपि अस्माभिः इदानीं पदानि दृष्टानि ये केऽपि आदेशाः विहिताः तेषाम् आदेशानां विधानाय यानि यानि निमित्तानि उक्तानि सन्ति तानि निमित्तानि समाने एव वाक्ये भवेयुः इति भावः। निमित्तनिमित्तिनोः एकवाक्यस्थत्वं स्यात् एवं खलु समानवाक्ये निघातयुष्मदस्मदादेशाः वक्तव्याः नाम एते युष्मदस्मदादेशाः निघाताः अर्थात् अनुदात्ताः ये च सर्वं तत्र सर्वं किं कथम् अनुदात्तं सर्वमपादादौ इत्यत्र यदुक्तम् अतः एते निघातादेशाः तत्र समाने एव वाक्ये अपेक्षिताः वर्तन्ते। अस्माभिः पूर्वं तादृशानि सर्वाणि उदाहरणानि दृष्टानि यत्र तत्र तत्र तत्तदुदाहरणं समाने एव वाक्ये वर्तन्ते। यत्र तु समानवाक्यत्वं नास्ति तस्य अस्माभिः प्रत्याख्यानमपि कृतं खण्डनमपि कृतं व्याख्यायां तत् पठितमपि। दीक्षितस्य श्लोकान् भवन्तः यदि पुनः पश्यन्ति एकवारं तर्हि तत्र भवन्तः तत्र अवधानेन ज्ञातुं शक्नुवन्ति यत् तत्र तत्र समाने एव वाक्ये एते आदेशाः उक्ताः वर्तन्ते इति। सम्यक् अग्रे कथयति निघातशब्दः अस्तु एतत् जातम् आम् अस्तु तर्हि इदानीं जिज्ञासा अस्ति किं नाम समानवाक्यम् एवं खलु समानवाक्यं नाम अस्य कः अर्थः इति तदर्थमपि वार्तिककृता स्पष्टता कृता वर्तते। अतः तद्वार्तिकमपि आनीय अत्र उपस्थापयति ग्रन्थकारः कथयति तत्र वार्तिकमग्रे अस्ति एकतिङ् वाक्यम् इति। तत्र वार्तिके द्वे पदे स्तः एकतिङ् इति एकं पदं वर्तते वाक्यम् इति च पदान्तरं वर्तते। सम्यक् तत्र एकतिङ् इत्यत्र कथयति नाम अत्र किं किं विवक्षितं कथयति तिङित्यनेन तिङन्तं विवक्षितं। तिङ्कः प्रत्ययसमुदायः अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति खलु उच्यते वा। अतः तत्र तिङ् इत्यनेन तिङन्तं प्रत्ययग्रहणे तदन्ताः ग्राह्याः कथयति तद् विग्रहं दर्शयति एकतिङ् इत्यस्य एकः तिङ् यस्य इति विग्रहः यस्य एकः तिङ् भवति अवरतः यस्मिन् वाक्ये अवरतः न एकः तिङ् एव अपेक्षितः
एवं खलु तद् वाक्यम् इत्युच्यते। अग्रे कथयति इदञ्च वाक्यलक्षणम् एतच्छास्त्रोपयोगी एव। एतच्छास्त्रोपयोगी एव। एतच्छास्त्रोपयोगः अस्य अस्ति इति एतच्छास्त्रोपयोगी। एतच्छास्त्रोपयोगिन् इति नकारान्तशब्दः तत्र वर्तते, इनि प्रत्ययान्तः अथवा इन् प्रत्ययान्तः। तस्य नपुंसकलिङ्गे इदं रूपम्। नैव किं वाक्यलक्षणं किं एतच्छास्त्रोपयोगी इति। नाम इदं वाक्यलक्षणं यद् वार्तिककृता उच्यते तदिदं शास्त्रलक्षणम् एतच्छास्त्रोपयोगी एव। इदं यत् अस्माकं शास्त्रं वर्तते व्याकरणशास्त्रं तच्छास्त्र उपयोगी एव अस्ति, अन्यत्र कदाचित् नापि स्यात्। अन्यत्र कदाचित् वाक्यस्य लक्षणं भिद्येत। तदेव कथयति किं तेन पश्य मृगो धावति इत्यादौ न अव्याप्तिः इति समर्थसूत्रे भाष्ये स्पष्टम्। अत्र तिङ्द्वयं वर्तते। क्व पश्य मृगो धावति। एकः तिङ् वर्तते पश्य दृशिरप्रेक्षणे इति धातोः लोटि प्रथमपुरुषस्य मध्यमपुरुषस्य एकवचने इदं क्रियापदं भवति। धावति धावु गतिशुद्ध्योः इति धातोः तत्र नाम लट् लकारे प्रथमपुरुषस्य एकवचने इदं क्रियापदं भवति। तत्र कथयति नाम इत्यादिषु न अव्याप्तिः इति समर्थसूत्रे भाष्ये स्पष्टम्। अव्याप्तिः कथं स्यात्? लक्षणं किम् अस्ति? एकतिङ्वाक्यं। तत्र च व्याख्याता किं कथयन् अस्ति? इदञ्च वाक्यलक्षणम् एतच्छास्त्रोपयोगी एव, नाम व्याकरणशास्त्रोपयोगी एव इदं भवति। तर्हि पश्य मृगो धावति इति यः प्रसङ्गः वर्तते सः प्रसङ्गः अथवा तदिदं वाक्यं शास्त्रसम्बद्धम् अथवा नाम तत्र व्याकरणशास्त्रसम्बद्धः विचारः कश्चन अस्ति वा अथवा शास्त्रान्तरीयः विचारः अपि तत्र क्रियते वा? कथयति इत्यादौ न अव्याप्तिः, नाम अस्य लक्षणस्य अव्याप्तिः न भवति इति समर्थसूत्रभाष्ये स्पष्टं। नाम समर्थसूत्रभाष्ये इदम् उक्तं वर्तते। नाम अत्रापि तर्हि नाम अव्याप्तिः यदि न भवति तर्हि अत्रापि एकतिङ्वाक्यमिति घटते खलु। त्वं पश्य मृगः धावति इत्येवं रीत्या अत्र वाक्यद्वयं तर्हि कल्पनीयम्। त्वं पश्य मृगः धावति, अर्थात् यः मृगः धावनक्रियां कुर्वन् वर्तते तं धावन्तं मृगं पश्य इति भावः। तर्हि अत्रापि इदं लक्षणं सङ्घटते इति वा अथवा भिन्ना अत्र विवक्षा वर्तते वा इति एतदर्थं तु अस्माभिः महाभाष्यमेव द्रष्टव्यम्। उद्ग्रन्थस्थः अयं सिद्धान्तः। सद्यः अत्र अस्माकं मनस्सु एतत् सम्बद्धाः विचाराः ये सन्ति उद्ग्रन्थे कृताः तेषां बीजारोपणं भवतु इति कृत्वा किञ्चिदेव अत्र तत्त्वबोधिनीमपि पश्यामः। तावत् यावत् अवगम्यते तत्र किञ्चित् संस्कारः एव निर्मितः भवतु। वैयाकरणभूषणसारे तु अत्र महान् विचारः अस्ति, परन्तु किञ्चिदिव अत्र पश्यामः। तत्त्वबोधिन्यां यदि भवतां हस्ते तत्त्वबोधिनी अस्ति तर्हि किं कथयति पश्यन्तु। तत्त्वबोधिन्यां
एकतिङ् इति कथयति। एकं तिङन्तं यत्र इति बहुव्रीहिः अग्रे कथयति। ननु ओदनस्त्वया पक्तव्यः तव भविष्यति इत्यत्र अतिप्रसङ्गः। ओदनस्त्वया पक्तव्यः तव भविष्यति। यद्यपि अस्मिन् वाक्ये एका एव क्रिया न क्रियाद्वयम् अस्ति, परन्तु तिङन्तम् एकमेव दृश्यते। ओदनस्त्वया पक्तव्यः तव भविष्यति इति तत्र नाम एकः तिङ् तत्र वर्तते। कथयति भविष्यति इत्यत्र अतिप्रसङ्गः, नाम अत्र अतिप्रसङ्गः नाम अतिव्याप्तिः। नाम अत्र वाक्यत्वं नाम अत्र समानवाक्यत्वं नापेक्षितम्। अत्र ओदनस्त्वया पक्तव्यः इति एकं वाक्यं, तव भविष्यति इति अपरं वाक्यं। कथयति कुतः अतिप्रसङ्गः नाम पक्तव्यः अस्ति इति अध्याहारेण, नाम तत्र अस्ति इति क्रियायाः अध्याहारः क्रियते। ओदनः तव पक्तव्यः अस्ति, नाम त्वया अस्य ओदनस्य पाकः कर्तव्यः वर्तते। यद्यपि तण्डुलस्य पाकः भवति, परन्तु तदेव नाम विक्लित्तिवस्थापन्नः तण्डुलः भवता कर्तव्यः इति विवक्षा तत्र। कथयति पक्तव्यः अस्ति इति अध्याहारेण भिन्नवाक्यतासमर्थने अपि, अत्र भिन्नवाक्यस्य समर्थनं क्रियते चेदपि। अग्रे कथयति पश्य मृगो धावति इत्यादौ सम्यक् एकवाक्यत्वव्यवहारः न स्यात्। सम्यक् नाम पश्य मृगो धावति नाम अत्र तु क्रियाद्वयं वर्तते। पश्य मृगः धावति इत्यादौ एकवाक्यत्वव्यवहारः एव न स्यात् इति चेत् सत्यं। कथयति प्रकृतोपयोगित्वेन इदमुक्तं। प्रकृतोपयोगि नाम इदं यत् शास्त्रं वर्तते, एतत् शास्त्रोपयोगि इदम् उक्तं। किमुक्तं नाम इदं लक्षणम् एकतिङ् वाक्यम् इति, अन्यत्र न इति कथयति अग्रे। पश्य मृगः इत्यादौ तु नाम पश्य मृगो धावति इत्यादौ तु अर्थैकत्वाद् एकं वाक्यं साकाङ्क्षं चेद्विभागे स्यात् इति शास्त्रान्तरप्रसिद्धत्वम् एव इत्येके। नाम तत्र शास्त्रान्तरे वाक्यलक्षणम् उक्तं वर्तते, तद् अत्र ग्राह्यं। क्व पश्य मृगो धावति इत्यत्र किं कथयति पश्यन्तु। अर्थैकत्वात् एकं वाक्यं साकाङ्क्षं चेत् नाम एतद् मीमांसाशास्त्रस्य वाक्यं भवति, अथवा मीमांसाशास्त्रस्य एषा उक्तिः भवति। तत्र वाक्यलक्षणं यद् उक्तम् अस्ति तद् वाक्यलक्षणमादाय पश्य मृगो धावति इत्यादिषु अर्थैक्यं पुरस्कृत्य तत्र सङ्गतिः क्रियते। तदेव कथयति अर्थैकत्वात् एकं वाक्यं साकाङ्क्षं चेद् विभागे स्यात्। साकाङ्क्षं यदि वर्तते तर्हि विभागे अपि तत्र एकवाक्यता स्यात् इति कश्चन तत्र विमर्शः कृतः वर्तते। तस्य अर्थस्य इतोपि विस्तरेण स्पष्टतया ज्ञानाय तु इदं वाक्यं तत्र शास्त्रान्तरे एव द्रष्टव्यं। तदेव कथयति इति शास्त्रान्तरप्रसिद्धत्वम् इत्येके। नाम अत्र शास्त्रान्तरे प्रसिद्धं वाक्यलक्षणं तेन सङ्गतिः अत्र क्रियते। पश्य मृगो धावति इति। अत्र तु यदुक्तम् एकतिङ् वाक्यं तत्तु तद्वाक्यत्वं नाम तेनानुसारं तु पश्य मृगो धावति इत्यस्य वाक्यत्वं न सम्भवेत्, यतोहि क्रियाद्वयं तिङ्द्वयं तत्र वर्तते। अतः अग्रे कथयति अन्ये तु आख्यातं सविशेषणं वाक्यम् इति वार्तिककारवचनपर्यालोचनया एकतिङ् इत्यत्र तिङन्तं विशेष्य समर्पकं विवक्षितम्। ततश्च पश्य मृगो धावति इत्यत्र तिङन्तद्वये सत्यपि इति भवेत् वस्तुतः। सत्यपि पश्य इत्यस्य एव विशेष्य समर्पकत्वात् नोक्तदोषः इत्याहुः।
केचन अत्र प्रकारान्तरेण सङ्गतिं कुर्वन्ति। आख्यातं सविशेषेण वाक्यमिति वार्तिकद्वारा अत्र सङ्गतिं कृत्वा दोषः नास्ति इति कथयन्ति। यतोहि तिङन्तद्वये सत्यपि पश्य इत्यस्य एव विशेष्यसमर्पकत्वं तत्र भवति। धावनक्रियायाः विशेष्यसमर्पकत्वं तत्र नास्ति। धावनक्रियायां विशेष्यभूतः भवति त्वं युष्मच्छब्दः। एवं खलु अत्र प्रौढाः विचाराः अपि सन्ति, उद्ग्रन्थाः अपि अत्र सूक्ष्मतया द्रष्टव्याः भवन्ति। अस्तु, अग्रे कथ्यते। एकशब्दः समानवचनः न तु संख्यावाची। बहुव्रीहिश्चायं क्व एकतिङ् वाक्यं, नाम तत्र संख्यावाचकत्वं नास्ति। समानः तिङ् यस्य इति उक्त्वा केचन अत्र सङ्गतिं कुर्वन्ति। कथयति बहुव्रीहिश्चायं, कथयति तेन ब्रूहि ब्रूहि देवदत्त, नाम समानत्वे, नाम तत्र ब्रूहि ब्रूहि पश्यन्तु समानरूपेण क्रियाद्वयं वर्तते। कथयति इत्यत्र वाक्यत्वात् आमन्त्रितनिघातः सिद्ध्यति इति समर्थसूत्रे कैयटः इति। तत्त्वबोधिनी अर्थात् प्रौढमनोरमायाः साक्षात् अपरं रूपम् इति भवति। अतः प्रकृते व्याख्यासु केचन विचाराः श्रुताः। पश्य मृगो धावति इत्यस्य विचारस्य, इत्यत्र विद्यमानस्य विचारस्य किञ्चन बीजारोपणम् अस्माकं बुद्धौ जातं। तत्रापि वाक्यत्वं सम्भवति। एकतिङ्वाक्यम् इत्यस्य प्रकारान्तरेण व्याख्यानमादाय तत्र तिङ्द्वयं यत्र श्रूयमाणं वर्तते तत्रापि तदेव, नाम आख्यातं सविशेषणं वाक्यम् इत्युक्त्वा एकतिङ् इत्यत्र तिङन्तं विशेष्यसमर्पकं भवति इति कृत्वा पश्य मृगो धावति इत्यत्र तिङन्तद्वये सत्यपि पश्य इत्यस्य एव विशेष्यसमर्पकत्वं भवति, न तु धावति इत्यस्य इति कृत्वा तत्र प्राधान्यम् एकस्याः एव क्रियायाः अथवा एकस्य एव तिङन्तस्य स्वीक्रियते, पश्य इत्येतस्य इति कृत्वा तत्रापि एकतिङ्वाक्यत्वं सङ्गच्छते इति अभिप्रायः कश्चन अस्माभिः अत्र व्याख्यासु श्रुतः। यावत् शक्यं तत्र बुद्धिः कर्तव्या। अन्यथा तत्र सामान्यतया सरलः अर्थः यः अस्माभिः अवगतः वार्तिकस्य तदेव सद्यः बुद्धौ भवतु। कः अर्थः? यस्मिन् वाक्ये एकं क्रियापदं श्रूयते तद्वाक्यं तद्वस्तुतः वाक्यं भवति। नाम यस्मिन् पदसमुदाये एकमेव क्रियापदम्, एकमेव तिङन्तं पदमिति वक्तव्यम्, एकमेव तिङन्तं पदं श्रूयते तत् वाक्यं तत्र किं भवति? तत्पदसमुदायः वाक्यम् इत्युच्यते इति भावः। सम्यक् कथयति। अग्रे व्याख्यातारं पश्यामः। ओदनमिति, नाम तत्र प्रत्युदाह्रियते। ओदनं पच तव भविष्यति कथयति। ओदनं पच इति एकं वाक्यम् अस्ति। तव व्याख्याता कथयन् अस्ति। ओदनं पच इत्येकं वाक्यं कथयति। तव भविष्यति इति अपरं वाक्यम्। एवं खलु, नाम इदम् ओदनं तव भविष्यति इति वाक्यान्तरं वर्तते। कथयति ततश्च तव इति युष्मच्छब्दस्य भिन्नवाक्यस्थात् पदात् परत्वात् नादेशः इति भावः। एवं खलु, नाम भिन्नं वाक्यं वर्तते, अतः तव इति तव भविष्यति इति यत्र द्वितीयं वाक्यं वर्तते तद् भिन्न, तद् यस्मात् पदात् परतः वर्तते तत्पदं भिन्ने वाक्ये वर्तते, तस्य अत्र निमित्तत्वं नैव स्वीकरिष्यते इति भावः। सम्यक्। अत्र सन्ति अन्येपि विचाराः, तान् विचारान् अग्रिमे पाठे वयं द्रक्ष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य वृत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र
त्रिपञ्चाशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः तत्र भवद्भ्यः।